ऋणाविमोचना श्री गणेशस्तोत्रम् विनियोगः। ओमस्या श्री ऋणाविमोचना महागणपतिस्तोत्र मंत्रस्य शुक्राचार्य ऋषिः ऋणाविमोचना महागणपतिर्देवता अनुष्टुप् छन्दः। ऋणाविमोचना महागणपति प्रीत्यार्थे जापे विनियोगः। ओम स्मरामि देवदेवेशां वक्रतुण्डां महाबलां षडाक्षरां कृपासिन्धुं नमामि ऋणमुक्तये। महागणपति वन्दे महासेतुं महाबलाम् एकमेवाद्वितीयां तु नमामि ऋणमुक्तये। एकाक्षरां त्वाम् एकदन्ताम् एकां ब्रह्मा सनातनां महाविघ्नहरां देवां नमामि ऋणमुक्तये। शुक्लांबरां शुक्लवर्णां शुक्लगन्धानुलेपनां सर्वशुक्लामयां देवां नमामि ऋणमुक्तये। रक्तांबरां रक्तवर्णां रक्तगन्धानुलेपनां रक्तपुष्पैः पूज्यमानां नमामि ऋणमुक्तये। कृष्णांबरां कृष्णवर्णां कृष्णगन्धानुलेपनां कृष्णजग्गोपवीतं च नमामि ऋणमुक्तये। पीतांबरां पीतवर्णां पीतगन्धानुलेपनां पीतपुष्पैः पूज्यमानां नमामि ऋणमुक्तये। सर्वाक्तकां सर्ववर्णां सर्वगन्धानुलेपनां सर्वपुष्पैः पूज्यमानां नमामि ऋणमुक्तये। एतद्ऋणहरां स्तोत्रम् त्रिसन्ध्यां या पठेत् नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्री गणेश स्तोत्रम् सम्पूर्णम्। ओम।